गणनायक अष्टकम्। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे। हरिः ओम्। एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। मौञ्जीकृष्णाजिनधरं नागयज्ञोपवीतिनं बालेन्दुशकलं मौलौ वन्देऽहं गणनायकम्। चित्ररत्नविचित्राङ्गं चित्रमाला विभूषितं कामरूपधरं देवं वन्देऽहं गणनायकम्। गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकम्। मूषिकोत्तममारुह्य देवासुरमहाहवे योद्धुकामं महावीरं वन्देऽहं गणनायकम्। यक्षकिन्नरगन्धर्व सिद्धविद्याधरैः सदा स्तूयमानं महाबाहुं वन्देऽहं गणनायकम्। अम्बिका हृदयानन्दं मातृभिः परिवेष्टितं भक्तप्रियं मदोन्मत्तं वन्देऽहं गणनायकम्। सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकम्। విద్యా వినయ విజయ వైభవాలకి సర్వకార్యసిద్ధికి పఠించవలసిన అష్టకం ఇది. గణాష్టకమిదం పుణ్యం యప్పఠేత్ సతతం వరః సిద్ధ్యంతి సర్వకార్యాణి విద్యావాన్ ధనవాన్ భవేత్. గణనాయకాష్టకం సంపూర్ణం.